हरे नमः। अद्य वयं पश्यामः तावत् कुशपवित्रकम् विधानतः प्राप्यते द्वौ कुशौ ग्रहयोः द्वयोः कुशयोः पवित्रनिर्माणं वयं करिष्यामः। तत्र सर्वादौ अत्र कुशाः सन्ति। सर्वेपि कुशाः अत्र अहम् उदकदिशि उपविष्टः अस्मि। अस्मात् उदकग्राः कुशाः इमे सन्ति, अग्रभागाः सन्ति, मूलाः सन्ति। तो अग्रभागमेव गृहीत्वा तद्वयं गृह्णीमः। सर्वादौ भोजनकाले यत्र उक्तमस्ति तत्र वर्तुलपवित्रं धार्यम् इति तस्य निर्माणं वयं पश्यामः। सर्वादौ अग्रतः एवं गृहीत्वा किञ्चित् कुटी कृत्य दक्षिणतः भ्रामयित्वा पृष्ठतः एव तस्य स्थापनम् इदमस्ति वर्तुलपवित्रकं यद् भोजनकाले ध्रियते। पुनश्च इदमेव दक्षिणतः भ्रामयित्वा इदानीं तत् अर्धं भ्रामितमासीत् पृष्ठतः, इदानीं पूर्वतः अत्र पूर्वं पृष्ठतः स्थापितमासीत्, इदं पूर्वतः पुनः अन्तः स्थाप्यते चेत् इयं ग्रन्थि ब्रह्मग्रन्थि इति उद्धृता अस्ति। एवम् अत्र इंग्लिश 8 इति अत्र ग्रन्थि भवति, इदं ब्रह्मग्रन्थि इति उच्यते। तत् सर्वदा द्विजैः धार्यम् इति सपवित्रकं यत्र यत्र वचनं वर्तते तत् एतादृशं पवित्रम् अत्र धार्यं भवति। इदानीम् अङ्गुलीयकं यत्र हस्ते यत् ध्रियते अनामिकायां तत् पश्यामः। तथैव द्वौ कुशौ गृहीत्वा एवं पाशादिकं कृत्वा पुनः अत्र कुशस्य यदि त्रोटनं क्रियते चेत् नखैः न त्रोटनीयं, नखेन इत्यपि धातव्यं भवति। एवम् अत्र भ्रामितं पुनः अतः स्थापितम्। एवं किञ्चित् कुशादिकास्ते कुतः शिक्षणं पड़ेगा, पुष्पदा हो गया। पार्श्वे बुद्ध्वा एवं तस्य ऊर्ध्वपिण्डवत् कृतम्। इदानीम् अनामिकागुणाङ्गुष्ठयोः संलग्नेन इदं ग्राह्यं, पुनः अग्रभागम् अपि मेलयित्वा अत्र योजनीयम्। तर्हि एवं तस्य आकारः भवति। अत्र किञ्चित् स्थानं त्यक्तव्यम्, येन अन्तिमे अस्यैव कर्षणं वर्तते। इदानीम् अत्र भागद्वयं जातमस्ति। तु अयं दक्षिणभागः वामभागः। दक्षिणभागे तत्र अङ्गुलीम् अवगुह्य इदं वामभागस्थकुश अत्र अन्तः कर्षणीय, तत्रैव पुनः अङ्गुली स्थापनं कर्तव्यं। पुनः पश्यामः, दक्षिणेन संस्थाप्य वामस्य कर्षणं, वामे एव पुनः अङ्गुलिस्थापनं, तत्र अङ्गुष्ठस्य स्थापनं। कारणम् इदानीम् इतः एव अस्य कर्षणं भविष्यति, यद् आदौ अस्माभिः स्थापितमासीत्। पुनः पश्यामः, यत् इदमस्ति तस्य पुनः कर्षणम् अस्माभिः करिष्यते। संस्थाप्य इदानीम् इदं गृहीत्वा कर्षणीयम्। इदं धार्यं पवित्रम् अभवत्।
एवम् अत्र पवित्रं निर्माणम् अभूत्। अस्य इदं शुद्धं वा अशुद्धं तद् पूर्वं द्रष्टव्यम्। अस्य ग्रन्थि एवं स्यात्, एवम् अस्य प्रकारः भवति, एवं तस्य गोलं ग्रन्थि भवति, पुनः इदं च अनामिकायां धर्तव्यम्। एवं धृत्वा पुनः कार्यं कर्तव्यम्। आचमनादिकं सन्ध्यादिकम् इदं सर्वं कर्तव्यम्। पुनः इदम् अस्माभिः धृतं तथैव धृतपवित्रकं कार्यं कर्तव्यम्। इदानीं कार्यं समाप्तं, कार्यस्य अवसाने सन्ध्यादिकं सर्वं विधाय विघ्नादिकं भोजनादिकं वैश्वदेवादिकं विधाय अस्य विसर्जनं कथं क्रियते तदपि अस्माभिः ध्यातव्यम्। तो तथैव इदम् उद्घाट्य इदम् उद्घटितम्। इदानीम् अत्र अहं रिक्तः अस्मि, किन्तु उद्घाट्य अत्र पात्रे वा जले इदं न क्षेप्तव्यम्। इदम् अस्य क्षेपणं मण्डले एव कर्तव्यम्, बहिरेव कर्तव्यम्। पात्रे अस्य क्षेपणं नास्ति। पात्रे क्षेपणे तत्र पङ्क्तिदूषणः इत्येव तत्र वचनं वर्तते। विरामः। हरये नमः।